প্রিয় দর্শক বন্ধুরা, পুরী জগন্নাথ মন্দিরের লাইভ দেখুন। ভিডিওটি যদি ভালো লাগে অবশ্যই লাইক সাবস্ক্রাইব एवं च प्रशासनमुच्यतः सुव्यवस्था विधीयते। अत्र अद्य रथयात्रा तत्र अनुष्ठीयते। तत्र रथयात्रा एवं च जगन्नाथस्य महत्त्वं तत्र चिन्तयन्तः बहवः भक्ताः ते तत्र भक्त्यर्घ्यं निवेदयन्ति। प्रभोः दिव्यं स्वरूपं वयं तत्र अवलोकयामः। एवं एतेषु भक्तेषु प्रोफेसर् वि कुटुम्बशास्त्री महोदयाः कथं निवेदयन्ति पश्यन्तु। तत्र अनन्या तृतीयात्रा तव विजयते विश्ववपुषो विराट रूपं साक्षात् नयन विषयं प्रापयति नः प्रसूता भुक्तिं स्यादिति कलन हेतौ जनततौ जगन्नाथ जयता जगन्नाथ जयता जगन्नाथ भगवतः मंगलगानं वदन्ति। अतुल्यः ते यात्रा शमयति मनोभेद कलुषम् अहंकारं राज्ञां विविध कुलजात्यादि जडतां विधत्ते स्नेहं च स्वजन इति भावं त्वयि नृणां जगन्नाथ त्वं मे गतिरगति कस्यासि भगवन् इयं यात्रा संसारात् भेदभावं दूरीकरोति। एवं सेव्य सेवक भावं सर्वत्र सेव्य सेवकों मध्ये यह समन्वय भासति। हे भगवन् त्वते माता श्रीमन् जनि विरहित भगवते किं भवान् रथयात्रा सन्दर्भे प्रतिवर्षं निज गृहं गच्छति इति जनाः वदन्ति, व्याख्याकाराः वदन्ति। तर्हि भवतः जन्म कदा अभवत्? दिदृक्ष्या वा तस्य क्वच सकल साख्यात्मक विभो। हे विभो, तव जननी का वर्तते? तव जन्मभूमि क्व वर्तते? कथं भवान् तत्र एवं यात्रा माध्यमेन कथं तत्र गन्तुं भवान् समुत्सुक भवति इति कविः गन्तव्यं यात्रा तदिह जनतोषाय च मृषा केवलं जनसन्तोषनिमित्तं प्रजानां मङ्गलनिमित्तं पतितपावनतरणनिमित्तं भवद्भिः इयं यात्रा प्रस्तूयते। अन्यथा भवतां जननी का वर्तते? भवतां जन्मस्थानं कुत्र वर्तते? हे जगन्नाथ त्वं मे गतिरगतिकस्य महाप्रभोः विचित्ररूपस्य दारुमयस्य देवस्य जगन्नाथस्य अद्य अद्भुता यात्रा भवति। एवं च वयं पश्यामः बडदाण्डे कथं नृत्यरताः सन्ति भक्ताः। कश्चित् हनुमतः वेषं स्वीकृत्य नृत्यं करोति, स प्रमाणं कर्तुम् इच्छति अहं श्रीरामभक्तः हनुमान्। यथा त्रेतया युगे हनुमान् सर्वस्वमपि समर्पितवान् प्रभोः कृते, सेव्यस्य कृते सेवकः। अतः अद्य महाप्रभुः जगन्नाथ श्रीरामरूपेण राजते। अतः तत् पुरतः भक्तः आत्मानं हनुमद्रूपेण तत्र उपस्थापयति। कथं नृत्यं करोति भक्तः हनुमद्रूपं स्वीकृत्य, तेन सह अन्येपि नृत्यं कुर्वन्ति। महाप्रभुः जगन्नाथः दारुदेवता कथं पश्यति? निशाभ्यां नयनाभ्याम् अवलोकयति। आनन्दैकरसं विरिञ्जवदनं भद्रान्वितं भद्रदं ध्यायेद बन्धनं प्रभु जगन्नाथं जगद्वन्दितं। कविरस्मि पंडित रजकिशोर त्रिपाठी महोदयः अत्र निवेदयति इति भवन्तः विचारयन्तु। एवं च इयं या यात्रा भवति गुण्डिचा यात्रा अति प्रसिद्धा यात्रा भवति। तत्र स्वयं तत्र कथयति, तत्र भारतीय ज्ञान परंपरायाम् इदं वर्णितमस्ति। विशेषतः ब्रह्मपुराणे अस्माकं तत्र दृष्टिः यदा गच्छति, आषाढ शुक्ल द्वितीयायाः रथयात्रा कालतः आषाढ शुक्ल नवमी बाहुळयात्रा पर्यन्तं